प्रिय छात्राः, लघुसिद्धान्तकौमुद्याः कक्षायां भवतां सर्वेषां स्वागतम्। लघुसिद्धान्तकौमुद्याः अन्तिमं प्रकरणं किम्? संज्ञाप्रकरणं, कारकप्रकरणं, समासप्रकरणं, स्त्रीप्रत्ययप्रकरणम्। अन्तिमं प्रकरणं किम्? स्त्रीप्रत्ययप्रकरणं लघुसिद्धान्तकौमुद्याः अन्तिमं प्रकरणम् अस्ति। स्त्रियाम् इति सूत्रे कति पदानि सन्ति? स्त्रीप्रत्ययप्रकरणस्य प्रथमं सूत्रमस्ति लघुकौमुद्यां स्त्रियाम्। अस्मिन् सूत्रे कति पदानि सन्ति? 5, 3, 2, 1। स्त्रियाम् इति सूत्रे एकं पदम् अस्ति। स्त्रियां सप्तम्यन्तं पदम् एकपदमिदं सूत्रम्। सूत्रार्थः वर्तते प्रातिपदिकात् अग्रोक्तप्रत्ययाः स्त्रियां भवन्ति। प्रातिपदिकात् केचन प्रत्ययाः भवन्ति, स्त्रियाम् अर्थे भवन्ति। तेषां प्रत्ययानाम् अर्थः कः? स्त्रीलिङ्गं, स्त्रीत्वं, ते प्रत्ययाः भवन्ति। अग्रोक्तप्रत्ययाः के? टाप्, डाप्, चाप्, गीम्, गीष्, गीन्, ऊङ्, ति। एते 8 प्रत्ययाः सन्ति। एते प्रत्ययाः केवलं प्रातिपदिकस्य स्त्रीलिङ्गे परिवर्तनं कुर्वन्ति। पुल्लिङ्गात् स्त्रीलिङ्गे परिवर्तनं कुर्वन्ति एते प्रत्ययाः। कस्य परिवर्तनं कुर्वन्ति? प्रातिपदिकस्य। अधुना प्रातिपदिकं किम् इति जिज्ञासा अस्ति। अर्थवान् वर्णसमुदायः प्रातिपदिकं भवति। वस्तुतः एकं सूत्रमस्ति, अर्थवदधातुरप्रत्ययः प्रातिपदिकम्। यथा कालम् अस्य सूत्रस्य अर्थं ज्ञास्यामः। अधुना सामान्यरूपेण अर्थः अस्ति अर्थवान् वर्णसमुदायः। वर्णसमूहः शब्दः भवति, अर्थवान् शब्दः प्रातिपदिकम्। संस्कृते एका उक्तिः वर्तते, अपदं न प्रयुञ्जीत। तर्हि यावत्पर्यन्तं पदं न भवति तावत्पर्यन्तम् अर्थवान् वर्णसमुदायः प्रातिपदिकं भवति, प्रातिपदिकनाम्ना उच्यते। यथा बाल, अस्मात् शब्दात् वर्णसमुदायात् सु, औ, जस् इत्यादि प्रत्ययाः नागताः। अतः अयं समुदायः पदं नास्ति, केवलं प्रातिपदिकमस्ति। यतोहि पदं किं भवति? अस्माभिः संज्ञाप्रकरणे पठितमेव, सुप्तिङन्तं पदम्। बालविसर्गरहितः शब्दः प्रातिपदिकं, बालः इति विसर्गसहितः शब्दः पदं भवति। संस्कृते वाक्येषु पदानामेव प्रयोगः क्रियते। स्त्रीप्रत्ययाः प्रातिपदिकात् भवन्ति। प्रातिपदिकस्य अग्रे स्थापिताः भवन्ति स्त्रीप्रत्ययाः, टाप्, डाप्, चाप् इत्यादयः। स्त्रियाम् इति कीदृशं सूत्रमस्ति? अधिकारसूत्रं, परिभाषासूत्रं, संज्ञासूत्रं, विधिसूत्रम्। अस्माभिः पूर्वं पठितमस्ति, सूत्रं षड्विधं भवति। सूत्रस्य 6 प्रकाराः भवन्ति। स्त्रियाम् इति कीदृशं सूत्रमस्ति? अधिकारसूत्रम्। समर्थानां प्रथमाद् वा इति एकं सूत्रमस्ति। अष्टाध्याय्यां चतुर्थे अध्याये प्रथमे पादे
द्व्यशीतितमं सूत्रम् एतदस्ति समर्थानां प्रथमाद्वा। अस्मात् पूर्वं स्त्रियाम् इति सूत्रात् परं समर्थानां प्रथमाद्वा इति सूत्रात् पूर्वं मध्ये एतस्य सूत्रस्य अधिकारः गच्छति। स्त्रियाम् इति सूत्रस्य अधिकारः वर्तते। अर्थात् स्त्रियाम् इति सूत्रात् आरभ्य समर्थानां प्रथमाद्वा इति सूत्रात् पूर्वं ये प्रत्ययाः उच्यन्ते ते स्त्रीप्रत्ययसंज्ञकाः भवन्ति इति अर्थः। स्त्रियाम् इत्यत्र कीदृशी सप्तमी? परसप्तमी, औपश्लेषिकसप्तमी, विषयसप्तमी, न कापि। विषयसप्तमी। बालशब्दस्य स्त्रीलिङ्गे किं रूपम्? सरलः प्रश्नः अस्ति। बालः इति पुल्लिङ्गे भवति, स्त्रीलिङ्गे किं रूपं? बाला, बाली, बालू, बालो। बाला। बालप्रातिपदिकात् टाप प्रत्यये सति बाला इति स्त्रीलिङ्गे रूपं भवति। बाला अत्र केन सूत्रेण टाप् प्रत्ययः? स्त्रियाम् इति सूत्रेण, अजाद्यतष्टाप् इति सूत्रेण, प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रेण, उगितश्च इति सूत्रेण। केन सूत्रेण टाप् प्रत्ययः? अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्ययः। बालप्रातिपदिकात् टाप् प्रत्ययः। अजाद्यतष्टाप् इति सूत्रे कति पदानि सन्ति? 5, 3, 2, 1। अजाद्यतष्टाप् इति सूत्रे द्वे पदे स्तः। द्विपदमिदं सूत्रम्। अजाद्यतः इति पञ्चम्यन्तं पदं, टाप् इति प्रथमान्तं पदम्। द्विपदमिदं सूत्रम्। अजाद्यतः इति पदे कः समासः? अजाद्यतः इत्यस्य अर्थः तदैव वयं ज्ञास्यामः यदा अस्य समासः ज्ञायते। बहुव्रीहिगर्भकद्वन्द्वः, बहुव्रीहिगर्भकद्विगुः, तत्पुरुषगर्भकद्वन्द्वः, कर्मधारयगर्भकबहुव्रीहिः। अजाद्यतः इति पदे कः समासः? बहुव्रीहिगर्भकद्वन्द्वः। कथमिति चेत् अग्रे द्रक्ष्यामः। समासस्य लौकिकविग्रहं पश्यामः। अज आदिर् येषां ते अजादयः। यस्मिन् गणे अज इति शब्दः आदिः वर्तते। अज आदिर् येषां ते अजादयः। बहुव्रीहि समासः अत्र पर्यन्तम्। पुनः द्वितीयः समासः अजादयश्च अत् च इति अजाद्यत् द्वन्द्वसमासः। अतः बहुव्रीहिगर्भकद्वन्द्वसमासः अत्र वर्तते। अधुना पञ्चम्यां विभक्त्यां तस्मात् अजाद्यतः। अज आदिरेषां ते अजादयः, अजादयश्च अच्च इति अजाद्यत्, तस्मात् अजाद्यतः। अत इत्यत्र तपरकरणमस्ति। तपरकरणं किमर्थं क्रियते? अस्माभिः पूर्वं पठितमासीत् तपरस्तत्कालस्य। तः परो यस्मात् स च तात् परश्च उच्चार्यमाण समकालस्यैव संज्ञा स्यात्। अत इत्यस्य अर्थः ह्रस्व अकारः। अतः सूत्रवृत्तिः, सूत्रार्थः एवं भवति। अजादीनाम् अकारान्तस्य च वाच्यं यत् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात्। सामान्यार्थम् अग्रे पश्यामः। अथवा अजादिगणे ये शब्दाः पठिताः सन्ति
तेषां शब्दानां यदि स्त्रीलिङ्गनिर्माणं करणीयं चेत् तदा टाप् प्रत्ययः भवेत्। पुनः अकारान्तशब्दाः ये भवन्ति, ह्रस्व अकारान्तशब्दाः ये भवन्ति, तेषां शब्दानां यदि स्त्रीलिङ्गनिर्माणं करणीयं चेत् तर्हि टाप् प्रत्ययः भवति। उदाहरणानि सन्ति अजा, एडका, अश्वा, चटका, मूषिका, बाला, वत्सा, होडा, मन्दा, विलाता, मेधा इत्यादि अजादिगणः। गंगा, सर्वा। अजादिगणः कः? अजादिगणे केवलम् अजा एव शब्दः न। अजादिगणे के शब्दाः पठिता? अजा, एडका, कोकिला, चटका, अश्वा, मूषिका, बाला, होडा, पाका, वत्सा, मन्दा, विलाता, पूर्वापहाणा, अपरापहाणा, कृञ्चा, उष्णिहा, देवविषा, ज्येष्ठा, कनिष्ठा, दष्ट्रा इति अयम् अजादिगणः। एतेषां शब्दानां निर्माणे स्त्रीलिङ्गे यदा निर्माणं भवति तदानीं टाप् प्रत्ययः भवति। तथा अज इति शब्दात् टाप् प्रत्ययः। सिद्धिः कथं भवति अग्रे पश्यामः। अजा बकरी भवति भाषायां, हिंदी भाषायाम्। एडका भेड़ भवति भाषायां। प्रयोगसिद्धिः अजा इत्यस्य शब्दस्य प्रयोगसिद्धिं पश्यामः। अज इति प्रातिपदिकात्। अज इति प्रातिपदिकमस्ति, यतोहि अयं वर्णसमुदायः अस्ति, वर्णानां समूहः अस्ति, पुनः अर्थवान् अस्ति। अस्य वर्णसमुदायस्य कश्चन अर्थः अस्ति, पशुविशेषः अर्थः। अतः अज इति प्रातिपदिकात्। स्त्रीत्वविवक्षायां वक्तुरिच्छा विवक्षा। स्त्रीत्वं कथनीयमस्ति, वक्तुः इच्छा जाता यत् अहं स्त्रीलिङ्गे वदामि। अज इति प्रातिपदिकात् स्त्रीत्वविवक्षायाम् अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्यये अज टाप् इति अवस्थायाम् अनुबन्धलोपे। अनुबन्धलोपः कः? यदा प इत्यस्य संज्ञा येन सूत्रेण भवति? हलन्त्यम् इति सूत्रेण। उपदेशे अन्त्यं हलित् स्यात्। अतः अस्य पकारस्य इति संज्ञा तस्य लोपः, पकारस्य लोपः। त इति इत्यस्य चूटु इत्यनेन इति संज्ञा तस्य लोपः इत्यनेन लोपः। अतः आ इति अवशिष्टः। अज आ इति अवस्थायाम् अकः सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घैकादेशे जकारोत्तरवर्ती अकारस्य तथा आकारस्य पूर्वपरयोः स्थाने आ इति सवर्णदीर्घैकादेशः भवति। अजा इति सिद्धम्। तथैव अन्येपि शब्दाः भवन्ति। यथा एडक शब्दात् टाप् प्रत्यये एडका, कोकिल शब्दात् टाप् प्रत्यये कोकिला, चटक शब्दात् टाप् प्रत्यये चटका, अश्व शब्दात् टाप् प्रत्यये अश्वा, मूषिक शब्दात् टाप् प्रत्यये मूषिका, बाल शब्दात् बाला, होड शब्दात् होडा, पाक शब्दात् पाका, वत्स शब्दात् टाप् प्रत्यये कृते वत्सा, मंद शब्दात् मंदा, विलात शब्दात् विलाता, पूर्वापहाण इत्यस्य स्त्रीलिंगे पूर्वापहाण, अपरापहाण इत्यस्य स्त्रीलिंगे अपरापहाण, कृञ्च इत्यस्य स्त्रीलिंगे कृञ्चा, उष्णिः इत्यस्य उष्णिहा, देवविष इत्यस्य स्त्रीलिंगे देवविषा, ज्येष्ठः इत्यस्य ज्येष्ठा, कनिष्ठः इत्यस्य स्त्रीलिंगे रूपं भवति कनिष्ठा, दष्ट्रः इत्यस्य स्त्रीलिंगे रूपं भवति दष्ट्रा। इत्थम् एतेभ्यः शब्देभ्यः टाप् प्रत्ययः भवति। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।